अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च। अहम आत्मा गुडाकेश सर्वभूत आशय स्थितः अहम आदिः च मध्यं च भूतानां अन्तः एव च। अहमात्मा गुडाकेश अहमात्मा गुडाकेश सर्वभूताशयस्थितः सर्वभूताशयस्थितः अहमादिश्च मध्यं च अहमादिश्च मध्यं च भूतानामन्त एव च भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च अहमादिश्च मध्यं च भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च।